शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अथ श्रीमन्नारायणीयं ध्यानम्। पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं पातालयेशमनिशं हृदि भावयामि। अथ श्रीमन्नारायणीयं प्रथमं दशकं श्रीभगवन्महिमानुवर्णनम्। सान्द्रानन्दावबोधात्मकमनुपमितं कालदेशावधिभ्यां निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनरुरुपुरुषार्थात्मकं ब्रह्मतत्त्वं तत्तावद्भाति साक्षात् गुरुपवनपुरे हन्तभाग्यं जनानाम्। एवं दुर्लभ्य वस्तुन्यपि सुलभतया हस्तलब्धे यदन्यत् तन्वा वाचा धिया वा भजति बत जनः क्षुद्रतैव स्फुटेयम्। एते तावत् वयन्तु स्थिरतर मनसा विश्वपीडापहत्यै निःशेषात्मानमेनं गुरुपवनपुराधीश्वमेवाश्रयामः। सत्त्वय्यत्तत्पराभ्याम परिकलनतो निर्मलं तेन तावत् यनासक्ति तावत् भूतैर्भूतेन्द्रियैस्ते वपुरिति बहुशः श्रूयते व्यासवाक्यम्। तत्स्वच्छत्वाद्यदच्छादित परसुखचिद्गर्भनिर्भास्य रूपं तस्मिन् धन्या रमन्ते श्रुतिमतिमधुरे सुग्रहे विग्रहे ते। निष्कम्पे नित्यपूर्णे निरवधि परमानन्दपीयूषरूपे निर्लीनानेकमुक्तावलि सुभगतमे निर्मल ब्रह्म सिन्धौ कल्लोलोल्लासतुल्यं खलु विमलतरं सत्त्वमाहुस्तदात्मा कस्मान्नो निष्कलस्त्वं सकल इति वचस्त्वत्कलास्वेव भूमन्। निर्व्यापारोऽपि निष्कारणमज भजसे यत्क्रियामीक्षणाख्यां तेनैवोदेति लीना प्रकृतिरसति कल्पादिकाले। तस्याः संशुद्धमंशं कमपिक्तमतिरोधायकं सत्त्वरूपं सत्त्वं धृत्वा ददासि स्वमहिमविभवाकुण्ठवैकुण्ठरूपम्। तत्ते प्रत्यग्रधाराधर ललिता कलायावली केलिकारं लावण्यस्यैकसारं सुकृतिजनदृशां पूर्णपुण्यावतारम्। लक्ष्मी निःशङ्कलीला निलय जनममृतस्य छन्दसन्दोहमन्तः सिञ्चत् सञ्चिन्तकानां वपुरं कलये मारुतागारनाथ। कष्टाते सृष्टिचेष्टा बहुतर भवत्खेतावः जीवभाजाम् इत्येवं पूर्वमालोचितमजितमया नैव मध्याभिजाने। नो चे जीवाः कथौ वा मधुरतरमिदं त्वत्पुश्चिद्रसार्द्रं नैत्रैश्चोत्रैश्च पीत्वा परमरससुधां बोधिपूरे रमेरन्। नम्राणां सन्निधत्ते सततमपि पुरस्तैरनभ्यर्थिनान् तानप्यर्थान् कामानजस्रं वितरति परमानन्दसान्द्राङ्गदिं च। इत्थन्निःशेषलभ्यो निरवधिकफलः पारिजातो हरे त्वं
क्षुद्रन्तं शक्रवाटी द्रुममभिलषति व्यर्थमर्थव्यरुजु व्यर्थमर्थे व्रजोऽयं कारुण्यात् काममन्यं ददति खलु परे स्वात्मतत्त्वं विशेषात् ऐश्वर्यादीशतेऽन्ये जगति परजने स्वात्मनोऽपीश्वरस्त्वम् त्वय्युच्चैरारमन्ते प्रतिपदमधुरे चेतनास्वीतभाग्याः त्वञ्चात्मा राम ये वेत्य तुलगुणगणाधार शौरे नमस्ते ऐश्वर्यं शङ्करादीश्वर विनियमनं विश्वतेजोहराणां तेजस्संहारि वीर्यं विमलमपि यशो विस्पृहैश्चोपगीतम् अंगासंगा सदा श्रीरखिलविदसि न क्वापि ते संगवार्ता तद्वातागारवासिन्मुरहर भगवच्छब्दमुख्याश्रयोऽसि इति श्रीमन्नारायणीये भगवन्महिमानुवर्णनं नाम प्रथमं दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते। अथ द्वितीयं दशकं भगवद्रूपवर्णनम्। सूर्यस्पर्धिकिरीटमूर्ध्वतिलकप्रोद्भासि फालान्तरं नेत्रमार्द्रहसितोल्लासं सुनासापुटम् गण्डोद्यन्मकराभकुण्डलयुगं कण्ठोज्ज्वलत्कौस्तुभं त्वद्रूपौवनमाल्यहारपटल श्रीवत्सदीप्तं भजेः। केयूराङ्गदकङ्कणोत्तममहारत्नाङ्गुलीयाङ्कित श्रीमद्बाहुश्चतुष्कसङ्गतगदा शङ्खारि पङ्खेरुहां काञ्चित् काञ्चन काञ्चिलाञ्चितलसत्पीताम्बरालम्बिनीम् आलम्बे विमलाम्बुजद्युतिपदां मूर्तिं तवार्तिच्छिदम् यत्रैलोक्यमहीयसोऽपि महितं सम्मोहनं मोहना कान्तां कान्तिनिधानतोऽपि मधुरं माधुर्यधुर्यादपि सौन्दर्योत्तरतोऽपि सुन्दरतरं तद्रूपमाश्चर्यतोऽप्याश्चर्यं भुवनेन कस्य कुतुकं पुष्णाति विष्णो विभो तत्तादृङ्मधुरात्मकं तव वपुः सम्प्राप्य सम्पन्मयी सा देवी परमोत्सुका चिरतरं नास्ते स्वभक्तेष्वपि तेनास्याबत कष्टमच्युत विभो त्वद्रूपमानोज्ञकः प्रेमस्थैर्यमयाद चापलबला चापल्यवार्तोदभूत् लक्ष्मीस्तावकरामणीयकहते कृतैर्वेयं परेष्वस्तिरे यस्मिन्नन्यदपि प्रमाणमधुना वक्ष्यामि लक्ष्मीपते ये त्वध्यानं गुणानुकीर्तनरसासक्ता हि भक्ता जनाः तेष्वेषा वसति स्थिरैव दयितः प्रस्ताव दत्तादरा एवं भूतमनोज्ञतान वसुधा निष्यन्द संदोहनं त्वद्रूपं परिचित्रसायनमयं चेतोहरं शृण्वतां सद्यः प्रेरयते मतिं मदयते रोमाञ्चयत्यङ्गकं व्यासिच्यपि शीतबाष्प विसरैरानन्दमूर्च्छोद्भवैः एवं भूततया हि भक्त्यभिहितो योगः स योगद्वयात् कर्म ज्ञानमयात् पुरुषोत्तमतरो योगीश्वरै गीयते सौन्दर्यैकर
सात्मके त्वयि खलु प्रेम प्रकर्षात्मिका भक्तिर्निश्रममेव विश्वपुरुषैर्लभ्या रमावल्लभ निष्कामं नियत स्वधर्मचरणं यत्कर्मयोगाभिधम् तद्दू तद्दूरै तद्दूरेत्यफलै यदोपनिषद ज्ञानोपलभ्यं पुनः तत्त्व तत्त्वो व्यक्ततया सुदुर्गमतरं चित्तस्य तस्माद् विभो त्वत्प्रेमात्मक भक्तिरेव सततं स्वाधीयसी श्रेयसी अत्यायासकराणि कर्मपटलान्याचार्य निर्यन्मलाः बोधे भक्तिपते तवापि युचिता तामा तामा यान्ति किं तावता क्लिष्ट्वा तर्कपते परन्तव ब्रह्माख्य मन्ये पुनः छिद्रार्धत्वमृते विचिन्त्य बहुभिः सिद्ध्यन्ति जन्मान्तरैः त्वद्भक्तिस्तु कथारसामृतस्जरी निर्मज्जनेन स्वयं सिद्ध्यन्ति विमलप्रबोधपदवीम् अक्लेशतस्तन्वन्ति तन्वती सत्यसिद्धिकरी जयन्त्यै विभो सैवास्तु मे त्वत्पद प्रेम प्रौढी रसार्धता धृतधरं वातालयाधीश्वर इति श्रीमन्नारायणीये भगवन् रूपवर्णनं नाम द्वितीयं दशकं समाप्तं। नारायणाखिल गुरो भगवन् नमस्ते। नारायणाखिल गुरो भगवन् नमस्ते। अथ तृतीयं दशकं भक्ति प्रार्थना भक्त स्वरूप वर्णनम्। पठन्तो नामानि प्रमथ परसिन्धौ निपतिताः स्मरन्तो रूपन्ते वरद कथयन्तो गुणकथाः चरन्तो ये भक्तास्त्वयि खलु रमन्ते परममून् अहं धन्यान् मन्ये समधिगत सर्वाभिलषितान् गदक्लिष्टं कष्टं तव चरणसेवारसभरे व्यनासक्तं चित्तं भवति बत विष्णो कुरुदयाम् भवत्पादाम्भोज स्मरण रसिको नाम निवहान् अहं गायं कुहचन विवत्स्यामि विजने कृपा ते जाता चेत् कृपा ते जाता चेत् किमिव न हि लभ्यन् तनुभृतां मदीयक्लेशौघ प्रशमनदशा नाम कियती न के लोकेऽस्मिन् अनिशमयि शोकाभिरहिताः भवद्भक्ता मुक्ता सुखगतिमसक्ता विदधते मुनिप्रौढारूढा जगति खलु गूढात्मगतयः भवत्पादाम्भोज स्मरण विरुजो नारद मुखाः चरन्तीशस्वैरं सतत परिनिर्भात परचित् सदानन्दाद्वैत प्रसर परिमग्नाः किमपरं भवद्भक्तिस्फीता भवतु मम सैव प्रशमयेत् अशेषक्लेशौघं न खलु हृदि सन्देहकणिका न चेद्व्यासस्योक्तिस्तव च वचनं नैगमवचः भवेन्मिथ्यारत्या पुरुष वचन प्रायमखिलं भवद्भक्तिस्तावत् प्रमुख मधुरा त्वद्गुणरसा किमप्यारूढा चेत् अखिल परिताप प्रशमनी पुनश्चान्ते स्वान्ते विमल परिबोधोदयमिलन् महानन्दाद्वैतं दिशति किमतः प्रार्थ्यमपरं विधूय क्लेशान् मे कुरु चरणयुग्मं धृतरसं भवेत् क्षेत्रप्राप्तौ करमपि च ते पूजनविधौ भवन्मूर्त्यालोके नयनमथते पादतुलसी
परिग्राणे ग्राणं श्रवणमपि ते चारुचरिते प्रभूता दिव्याधि प्रसभचलिते मामकहृदि त्वदीयं तद्रूपं परमहस चिद्रूपमुदीयात् उदच्छद्रो माञ्चो गरित बहु हर्षाश्रुनिवहः यथा विस्मर्यासं दुरुपशम पीडा परिभवान् मरुद्गेहाधीश त्वयि खलु पराञ्चोऽपि सुखिनः भवत्स्नेही सोऽहं शुभः परितप्ये च विकट किमिद किमिदम् अकीर्तिस्ते मा भू वरद गदभारं प्रशमयन् भवद्भक्तो स्तं झटिति कुर्मा कंसदमना किमुक्तैर्भूयोभिस्तव हि करुणा यावदुदीयात् अहं तावद्देव प्रहितविविधार्थप्रलपितः पुरः क्लिप्ते पादे वरद तव नेष्यामि दिवसान् यथाशक्तिव्यक्तं नतिनुति निषेवा विरचयन् इति श्रीमन्नारायणीये भक्तस्वरूपवर्णनं नाम तृतीयं दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते। अथ चतुर्थमा दशकम् अष्टाङ्गयोगवर्णनं योगसिद्धिवर्णनं च कल्यतां मम कुरुष्व तावतीं कल्यते भवदुपासनय्यया स्पष्टमष्टविधयोगचर्यया पुष्टया श्रुतव तुष्टिमाप्नुयाम ब्रह्मचर्य दृढतादिवीर्यमैराप्लवादि नियमैश्च पाविताः कुर्महे दृढममि सुखासनं पंकजाद्यमपि वा भवत्पराः तारमन्तरनुचिन्त्य सन्ततं प्राणवायुमभियम्य निर्मलाः इन्द्रियाणि विषयादतापहृतया स्महे भवदुपासनोन्मुखाः अस्फुटेव पुषिते प्रयत्नतः धारयेम दिशनां मुहुर्मुहुः तेन भक्तिरसमन्तरार्द्रतामुद्वहेम भवदङ्घ्रिचिन्तकाः विस्फुटावयवभेद सुन्दरं त्वद्वपुःशुचिरशीलनावशात् आश्रमं मनसि चिन्तयामहे ध्यानयोगनिरतास्त्वदाश्रयाः ध्यायतां सकलमूर्तिमीदृशीम् उन्मिषन्नपि मधुरता हतात्मनां सान्द्रमोदरसरान्तरूपमान्तर ब्रह्मरूपमयि तेव भास्वते तत्समास्वदनरूपिणीं स्थितिं त्वत्समाधिमयि विश्वनायक आश्रिताः पुनरतः परच्युतौ वारभेमहि च धारणादिकम् इत्थमभ्यसन निर्बलोल्लसत् त्वत्परात्मसुख कल्पितोत्सवाः मुक्तभक्तकुलमौलिताङ्गताः सञ्चरेम शुकनारदादिवत् त्वत्समाधिविजये तु यः पुनर्मङ्क्षुमोक्षरसिकः क्रमेण वा योगवश्यमनिलं षडाश्रयैरुन्नयत्यजमु सुषुम्नयाशनैः लिङ्गदेहमपि सन्त्यजन्नतः लीयते त्वयि परे निराग्रहः ऊर्ध्वलोककुतुकी तु मूर्धतः सार्धमेव करणैर्निरीयते पक्षगैरुत्तरायणजुषा च दैवतैः प्रापितो रविपदं भवत्परः मोदवान् ध्रुवपदान्तमीयते
आस्तितोत्तमः आलये यदा शेषवक्त्रदहनोष्म नार्जते ईयते भवदुपाश्रयस्तदा वेदसः पदमपतः पुरैव वा तत्र वा तव पदे तव बसव प्राकृतप्रलय एति मुक्तिताम् स्वेच्छया खलु पुरा विमुच्यते संविविच्य जगदण्डमोजसा तस्य च क्षितिपयो महानिलद्यो महत् प्रकृतिसप्तकावृतिः तत्तदात्मकतया विशन् सुखी यान्ति ते पदमनावृतं विभो अर्चिरादिगतिमीदृशीं व्रजनविच्युतिं न भजते जगत्पते सच्चिदात्मक भवद्गुणोदयानुच्चरणन्त मनिलेश पाहि मनिलेश पाहि मां श्रीमन्नारायणीये अष्टांग योग वर्णनम योग सिद्धि वर्णनम चेति चतुर्थदशकं समाप्तं नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते अथ पंचमं दशकं विराट पुरुषोत्पत्ति वर्णनम् व्यक्ता व्यक्तमिदन्न किंचिद भवेत् व्यक्ता व्यक्तमिदन्न किंचिद भवत् प्राकृत प्रक्षये मायायां गुणसाम्य रुद्र विकृतौ त्वय्या गताया लयम् नो मृत्युश्च तदा मृतञ्च समभून्नान्हो न रात्रे स्थितिः तत्रैकस्त्वमशिष्यथाः किल परानंद प्रकाशात्मना कालः कर्म गुणाश्च जीवनिवः विश्वञ्च कार्यौ विभो चिल्लीलारतिमेयुषी त्वयि तदा निर्लीना नता माययुः तेषान्नैव वदन्त्य सत्त्वमयि भो शक्त्यात्मना तिष्ठताम् नो चेत् किं गगना प्रसून सदृशां भूयो भवेत् सम्भवः एवञ्च विपरार्धकालविगता वीक्षांसि सृक्षात्मिकां बिभ्राणे त्वयि चुक्षुभे त्रिभुवननीभावाय माया स्वयं मायातः खलु कालशक्तिर् अखिलादृष्ट स्वभावोऽपि च प्रादुर्भूय गुणान् विकस्य विदधुस्तस्या सहाया क्रियाम् माया सन्निहितो प्रविष्ट वपुषा साक्षीति गीतो भवान् वेदैस्तां प्रतिबिम्बतो विविशिवान् जीवोऽपि नैवापरः कालादि प्रतिबोधितात् भवता संचोदिता च स्वयं माया सा खलु बुद्धितत्त्वमसृजौ ज्योऽसौ महानुच्यते तत्रासौ त्रिगुणात्मकोऽपि च सत्त्वप्रधान स्वयं जीवेऽस्मिन् खलु निर्विकल्पमहमित्युद्बोधनिष्पादकः चक्रेऽस्मिन् सविकल्पबोधक महन्तत्वं महान् कल्वसौ सम्पुष्टं त्रिगुणैस्तमोदितबहुलं विष्णोर्भवत्प्रेरणात् सोऽहं च त्रिगुणक्रमात् त्रिविधथा मासाद्य वैकारिकः भूयस्तैजसतामसाविति भवन्नाद्येन सत्त्वात्मना देवानिन्द्रियमानिनो कृतदिशा पातार्कपाश्यश्विनः पन्नीन्द्राच्युतमित्रकान् विदुविधि श्रीरुद्रशारीरकान् भूमन्मानसबुद्ध्यहङ्कृतिमिलच्चित्ताख्य प्रत्यन्वितं तच्चान्तःकरणौ विभो तव बलात् सत्त्वांश एवासृजत् जातस्तैजसतो दशेन्द्रियगणा
तामसांशात् पुनः तन्मात्रन्नभसो मरुत्पुरपते शब्दो जनी त्वद्बलात् शब्दात् व्योम ततः ससर्जित विभो स्पर्शन्ततो मारुतम् तस्माद्रूपमतो महोयञ्च महोत च रसं तोयञ्च गन्धं महीम् एवं माधव पूर्वकलना एवं माधव पूर्वकलनादाद्य धर्मान्वितं भूतग्राममिमं त्वमेव भगवन् प्राकाशयस्तामसात् गणास्तथेन्द्रियगणा देवाश्च जाताः पृथक् नो शेकुर्भुवनाण्ड निर्मितविधौ देवैरमी बिस्तदा त्वन्नानाविध सूक्तिभिर्नुतगणस्तत्त्वान्यमून्यान् विषम् चेष्टाशक्तिमुदीर्य तानि घटयन् हैरण्यमण्डौ व्यथाः यदाह अण्डन् तत्खलु पूर्वसृष्टसलिले तिष्ठत् सहस्रं समाः निर्भिन्दन्न कृताश्चतुर्दश जगद्रूपौ विराडाः वयम् साहस्रैः करपादमूर्धनि वहै निःशेष जीवात्मकः निर्भातोऽसि मरुत्पुराधिपसमां त्रायस्व सर्वामयात् इति श्रीमन्नारायणीये विराट पुरुषोत्पत्ति वर्णनं नाम पंचमं दशकं समाप्तं। नारायणाखिल गुरो भगवन् नमस्ते। नारायणाखिल गुरो भगवन् नमस्ते। अथ षष्ठं दशकं विराट स्वरूप वर्णनं विराट देहस्य जगतात्मत्ववर्णनम् एवं चतुर्दश जगन्मयताङ्गतस्य पातालमीश तव पादतलौ वदन्ति पादोर्ध्वदेशमपि देवरसातलन्ते गुल्पद्वयं खलु महातलमद्भुतात्मन् जङ्गे तलातलमथो सुतलं च जानु किञ्चोरुभागयुगलौ वितलातले द्वे क्षोणीतलं जगनमम्बरमङ्गनाभिः पक्षश्च शक्रनिलयस्त्व चक्रपाणि ग्रीवामहस्तव मुखञ्च जनस्तपस्तु भालं शिरस्तव समस्तमयस्य सत्यम् एवं जगन्मयतनो जगदाश्रितैरप्यन्यैर्निर्बद्धवपुषे भगवन् नमस्ते त्वद्ब्रह्मरन्ध्रपदमीश्वर विश्वकन्द चन्दांसि केशव घनास्तव केशपाशाः उल्लासि चिल्लियुगलन् दुहिणस्य गेहं पक्ष्माणि रात्रिदिवसौ सविता च नेत्रे निःशेष विश्वरचना च कटाक्ष मोक्षः कर्णौ दिशोऽश्वियुगलन् तव नासिके द्वे लोभत्रपे च भगवन् नदरत् लोभत्रपे च भगवन् नदरोत्तरोष्टौ तारागणाश्च दशनाश्चमनश्च दंष्ट्रा मायाविलासः सहसितं श्वसितं समीरः जिह्वाजलौ वचनमीश शकुन्तपङ्क्तिः सिद्धादयस्वरगणा मुखरन्ध्रमग्निः देवा भुजास्तनयुगं तव धर्मदेवः पृष्टं त्वधर्म इह देव मनः सुधांशुः अव्यक्तमेव हृदयाम्बुजमम्बुजाक्ष उषिः समुद्रनिवः वसनन्तु सन्ध्ये शेफः प्रजापतिरसौ ऋषणौ च मित्रः श्रोणीस्थलं मृगगणा पदयोर्नखास्ते
हस्त्युष्ट्र सैन्धवमुखा वमुखा गमनं तु कालः विप्रादिवर्णभवनौ वदनाब्जबाहु चारुरुयुग्मचरणौ करुणाबुधेत्ते संसार चक्रमयि चक्रधर क्रियास्ते वीर्यं महासुरगणो सुरगणोऽस्ति कुलानि शैलाः नाड्यः सरित् समुदस्य तरवश्च रोमजीया दिदौ वपुरनिर्वचनीयमीश इतृक् इतृक् जगन्मय वपुस्तव कर्मभाजां कर्मावसान समये स्मरणीयमाहुः तस्यान्तरात्मवपुषे विमलात्मनेते वातालयपि नमोस्तु निरुन्धिरोगान् इति श्रीमन्नारायणीये जगतात्मत्ववर्णनं विराटदेहस्य जगतात्मत्ववर्णनं नाम षष्ठमदशकं सम्पूर्णं। नारायणाखिल गुरु भगवन्नमस्ते। नारायणाखिल गुरु भगवन्नमस्ते। अथ सप्तमदशकम् हिरण्यगर्भोत्पत्ति वैकुण्ठवर्णनम्। एवं देव चतुर्दशात्मक जगद्रूपेण जातः पुनः तस्योर्ध्वं खलु सत्यलोकनिलये जातोऽसि दाता स्वयं यं शंसन्ति हिरण्यगर्भमखिल त्रैलोक्यजीवात्मकं यो भूत्स्वीतरजो विकार विकसन्नान सिसृक्षारसः सोऽयौ विश्वविसर्गदत्तहृदय सम्पश्यमानः स्वयं बोधं कल्वनवाप्य विश्वविषयं चिन्ताकुलस्तस्तिवान् तावत्त्वं जगतां पते तपेत् एवं हि वैहायसी वाणी मे नमशिश्रव श्रुतिसुखां पूर्वस्तप प्रेरणाम् कोऽसौ वदत्युपामिनि कोऽसौ वदत्युपुमानिति जलापूर्णे जगन्मण्डले दिक्षु द्वीक्ष किमप्यनीक्षितवता वाक्यार्थमुत्पश्यता दिव्यौ वर्षसहस्रसमाप्ततपसो तेन त्वमाराधितः तस्मै दर्शितवान् स्वनिलयं वैकुण्ठमेकाद्भुतं माया यत्र कदापि नो विकुरुते भाते जगदभ्यो बहिः शोकक्रोध विमोह सात्वमसुखा भावास्तु दूरं गताः सान्द्रानन्दजरी च यत्र परमज्योतिप्रकाशात्मके तत्ते धाम विभावितौ विजयते वैकुण्ठरूपौ विभो यस्मिन्नाम चतुर्भुजा हरिमणिश्यामा यस्मिन्नाम चतुर्भुजा हरिमणिश्याम श्यामवदात तद्विषः नानाभूषणरत्नदीपितदिशा राजरिमानालयाः भक्ति प्राप्य तथा विधोन्नतपदाः दीव्यन्ति दिव्यजनाः तत्ते धाम निरस्त सर्वशमलं वैकुण्ठरूपं जयेत् नाना दिव्यवधूजनैर्विवृता विद्युल्लतातुल्यया विश्वोन्मादन्त्यगात्रलतया विद्योतिताशान्तरा त्वत्पादाम्बुज सौरभैककुतुका लक्ष्मी स्वयं लक्ष्यते यस्मिन् विस्मयनीव दिव्यविभवा तत्ते पदं देहि माम् तत्रैवं प्रतिदर्शितं निजपदे रत्नासनाध्यासितं पार्श्वत्कोटिलसत्किरीटकटकाद्या कल्पदीपाकृतिः श्रीवत्साङ्कितमात्तकौस्तुभमणि उच्चायारुणं कारणम्
विश्वेशां तव रूपमैक्षत विधि तस्ते विभो भातु मे कालाम्भोदकलाय कोमलरुचि चक्रेण चक्रं दिशाः आवृण्वानद आवृण्वानमुदार मन्दहसितंस्यन्द प्रसन्नानात्मनम् राजत्कम्बुगदारि पङ्कजगद श्रीमद्भुजामण्डलम् स्रष्टुस्तुष्टिकरौ वपुस्तव विभो मद्रोगमुद्वासयेत् दृष्ट्वा संवृतः सम्भ्रमः कमलभूस्त्वत्पादां पादपाथोरुहे हर्षावेश हर्षावेशवंशविदः निपतितः प्रीत्या कृतार्थी भवान् जानस्ते मूर्तिः जानास्येव मनीषितं मम विभो ज्ञानं तदा पादय द्वैताद्वैतभवस्वरूप इत्याष्टं त्वां भजे आताम्रे चरणे विनम्रमततं हस्तेन हस्ते स्पृशं बोधस्ते भविता न सर्गविधि वैर्बन्धोऽपि सञ्जायते इत्याभाष्य गिरं प्रतोष्य नितरां तच्चित्तगूढस्वयं सृष्टौ तं धैर्यस् भगवन्नुल्लासयोल्लागतम् इति श्रीमन्नारायणीये ब्रह्म हिरण्यगर्भोत्ति वैकुण्ठवर्णनं नाम सप्तदशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ अष्टमं दशकं प्रलय प्रवर्णनं जगत्सृष्टिप्रकारवर्णनं च एवं तावत् प्राकृत प्रक्षयान्ते ब्राह्मे कल्पे ह्यादिमे लब्धजन्म ब्रह्मा भूयस्त्वत्त एवाप्यवेदान् सृष्टिं चक्रे पूर्वकल्पोपमानां सोऽयं चतुर्युगसहस्रमितान्यहानि तावन्मिताश्च रजनीर्बहुशो निधाय निद्रात्यसौ त्वयि निलीय समं स्वसृष्टैः नैमित्तिकप्राकृतप्रलय नैमित्तिकप्रलयमाहुरतोऽस्य रात्रिम् अस्मादृशां पुनरहर्मुखकृत्य तुल्यां सृष्टिं करोत्यनुदिनं भवत्प्रसादात् प्राक्ब्राह्मकल्पजनुषां च परायुगां तु सुप्तप्रबोधनसमास्ति तदा विसृष्टिः पञ्चाशदब्धमधुना स्ववयोर्धरूपम् एकं परार्धमतिवृत्य हि वर्ततेऽसौ तत्रान्त्यरात्रि जनितान् कथयामि भूमन् पश्चादिनावतरणे च भवद्विलासान् दिनावसाने च सरोजयोनिः सुषुप्तिकामस्त्वयि सन्निलील्ये जगन्ति च त्वज्जठरं समीयुः तद्दे समीयुः तदेदमे कार्णवमास विश्वम् तवैव वेशे फणिराजशेषे जलैकशेषे भुवने स्म शेषे आनन्दसान्द्रानुभवस्वरूपः स्वयोगनिद्रा परिमुद्रितात्मा कालाख्यशक्तिं प्रलयावसाने प्रबोधयेत्या किलादौ त्वया प्रसुप्तं परिसुप्तशक्तिव्रजेन तत्राख्य जीवधाम्ना चतुर्युगाणां च सहस्रमेव त्वयि प्रसुप्ते पुनरद्वितीये कालाख्यशक्तिः प्रथमप्रबुद्धा प्राबोधयत्वां किल विश्वनाथा
विबुध्य च त्वं जलगर्भ शायिन् विलोक्य लोकान् अखिलान् प्रलीनान् तेष्वैव सूक्ष्मात्मतया निजातः स्थितेषु विश्वेषु दताशु दृष्टिम् ततस्त्वदीयादीनाभिरन्ध्रान् उदञ्चित किञ्चन दिव्यपद्मम् निलीन निःशेष पदार्थमाला संक्षेपरूपं मुकुलायमानम् तदेतदम्बोरुह कुट्मलन्ते कलेभरात्तोयपते प्ररूढम् बहिर्निरीतं परिसस्फुरद्भिः स्वधामविर्वान्तमलन्यकृन्तत् सम्पुल्लपत्रे नितरां विचित्रे तस्मिन् भवदीर्यधृते सरोजे पद्मजन्मा विधिराविरासि स्वयं प्रबुद्धा किल वेदराशिः अस्मिन् परात्मन्ननुपादमकल्पे त्वमित्थमुत्थापित पद्मयोनिः अनन्तभूमा मम रोगराशिं निरुन्दिवातालय वास विष्णु इति श्रीमन्नारायणीये प्रलयवर्णनं जगत्सृष्टिप्रकारवर्णनं चेति अष्टमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ नवमं दशकं जगत्सृष्टिवर्णनं स्थितस्य कमलोद्भवस्तव हि नाभिपङ्केरुहे कुतस्विविधमम्बुधा उदितमित्यनालोकयन् तदीक्षण कुतूहलात् प्रतिदिशौ विवृत्ताननः चतुर्वदनतामगाद्विकसदष्ट दृष्ट्यम्बुजां महार्णवविघूर्णितं कमलमेव तत्केवलं विलोक्य तदुपाश्रयन् तवोतनुं तु नालोकयन् कयेश कमलोदरे महति निस्सहायो ह्यहम् कुतस्वदितमम्बुजं समदनीति चिन्तामगात् अमुष्य हि सरोरुहः किमपि कारणं सम्भवेत् इति स्म कृतनिश्चयः स खलु नालरन्ध्राध्वना स्वयोगबलविद्यया समवरूढवान् प्रौढधीः त्वदीयमतिमोहनं न तु कलेबरं दृष्टवान् ततः स कलनालिका विवरमार्गगो मार्गयन् प्रयस्य शतवत्सरः किमपि नैव संदृष्टवान् निवृत्य कमलोदरे सुकनिशन् एकाग्रदीः समाधिबलमाददे भवदनुग्रहैकाग्रही शतेन परिवत्सरे दृढसमाधिबन्धोल्लसत् प्रबोध विशदीकृतस्य खलु पद्मिनी सम्भवः अदृष्टचरमद्भुतं ते वही रूपमन्तर्दृशा यचष्टपरितुष्टधीर्भुजग भोगभागाश्रयम् किरीटमकुटोल्लसत्किरीट हारकेयूरयुक् मणिस्फुरतिरे अखिलं सुपरिवीतपीताम्बरं कलाय कुसुमप्रभं गलतलोल्लसत्कौस्तुभं वपुस्तदयि भावये कमलजन्मने दर्शितम् श्रुतिप्रकरदर्शित प्रचुर वैभव श्रीपते हरे जय जय प्रभो पदमुपैषि दृष्ट्यां दृशः पुरुष्वदयमाशु मे भुवननिर्मितौ कर्मठाम् इति द्रुहिणवर्णिता स्वगुणभं हिमा पाहि मां लभस्व भुवनत्रयी रचनदक्षतामक्षतां गृहाणमदनग्रहं कुरु तपश्च भूयो विधे भवत्वकिल साधनी मयि च भक्तिरत्युत्कटे उदीर्य गिरमादता मुदितचेतसं शतं कृततापस्ततः स खलु दिव्य संवत्सरान् अवाप्य च
तपोबलम् अतिबलं च पूर्वाधिकम् उदीक्ष्य किल कम्पित पंकजं वायुना भवद्बलविजृम्भित पवनपातसीपीतवान् तवैव कृपया पुनः सरसिजेन तेनैव वः प्रकल्प्य भुवनत्रयीं प्रवृत्ते प्रजानिर्मितौ तथाविध कृपाभरो गुरुप गुरुमरुत्पुराधीश्वर त्वमाशु परिपाहि मां गुरुदयोक्षितैरीक्षितैः इति श्रीमन्नारायणीये जगत्सृष्टिवर्णनं नाम नवमं दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते। अथ श्रीमन्नारायणीयं दशमं दशकं सृष्टिवैविध्यवर्णनं वैकुण्ठवर्तित बलोत्थ भवत्प्रसादात् योनि निरसृजत् किल जीवदेहान् स्तास्नूनि भूर्गमयानि तथा तिरश्चां जातिर्मनुष्य निवहानपि देवभेदान् मिथ्याग्रहास्मिन् मतिराग विकोपभीतिः अज्ञानवृत्तिमिति पञ्चविधां स सृष्ट्वा उद्दाम तामस पदार्थ विधानधूनः तेने त्वदीय चरण स्मरणौ विशुद्ध्यै तावत् ससर्ज मनसा सनकं सनन्दं भूयः सनातन मुनिञ्च सनत्कुमारं ते सृष्टिकर्मणि तु तेन नियुज्यमानः त्वत्पादभक्तिरसिका जगृहुर्नवाणि तावत् प्रकोपमुदितं प्रतिरुन्धतोस्य भ्रूमध्यतो जनिमृडो भवदेकदेशः नामानि मे कुरुपदानि च हा विरिञ्चे यादौ रुरोद किल तेन रुद्रनाम एक तावन्त्य दत्त च पदानि भवत्प्रणुन्नः एकादशाह्वयतया च विभिन्न रूपं रुद्रौ विधाय दयिता वनिताश्च दत्त्वा तावन्त्य दत्त च पदानि भवत्प्रणुन्नः प्राह प्रजा विरचनाय च सादरन्तं रुद्राभिसृष्ट भयदाकृति रुद्रसङ्गं सम्पूर्यमाण भुवनत्रयभीतचेताः मामा प्रजासृज तपश्चर सृष्ट मङ्गलायत् मङ्गलायाचष्टतं कमलभूर्भवदीरितात्मा तस्यात सर्गरसिकस्य मरीचिरतिः तत्राङ्गिराः क्रतुमनी पुलस्त्यः अङ्गादजायत भृगुश्च वसिष्ठदक्षौ श्रीनारदश्च भगवन् भवदङ्घ्रिदासः धर्मादिकानि विसृजन्नत कर्दमञ्च वाणीं विदाय विधिरङ्गजसङ्कुलो भूत् तद्बोधितैः सनकदक्षमुखैस्तनूजैः उद्बोधितश्च विररामतमो विमुञ्चन् वेदान् पुराण निवहानपि सर्वविद्याः कुर्वन् निजानन गणा चतुराननोऽसौ पुत्रेषु तेषु विनिधाय सर्गवृद्धिं प्राप्नुवंस्त्वं पदाम्बुजमाश्रितो भूत् जानन्नुपायमथ देहमजो विभज्य श्रीपुंसभावमभजन्मन्त नुदद्भ्यां ताभ्याञ्च मानुषकुलानि विवर्ध्यस्त्वं गोविन्दमारुत उरेश निरुन्धिरो रोगान् इति श्रीमन्नारायणीये सृष्टिवैविध्यवर्णनं नाम
दशमं दशकं समाप्तं नारायणाखिल गुरु भगवन्नमस्ते नारायणाखिल गुरु भगवन्नमस्ते अथ एकादशं दशकं सनकादीनां वैकुण्ठप्रवेशवर्णनं जयविजयशापवर्णनं हिरण्याक्ष हिरण्यकशिपोत्पत्तिवर्णनं च क्रमेण सर्गे परिवर्धमाने कदापि दिव्या सनकादयस्ते भवद्भिलोकाय विकुण्ठलोकं प्रपेदिरे मारुतमन्दिरेश मानोज्ञनैः श्रेयसः काननाद्यैः अनेकवापि मणिमन्दिरैश्च अनोपमं तं भवतो निकेतं मुनीश्वरः प्रापुरतीतकक्ष्याः भवद्विदृक्षून् भवनं विविक्षून् द्वास्तौ जयस्तान् विजयोऽप्यरुन्धाम् तेषां च चित्ते पतमापकोपः सर्वं भवेत् प्रेरणयैव वैकुण्ठलोकानुचितप्रचेष्टौ कष्टौ युवान् दैत्यगतिं भजेत्ताम् इति प्रशप्तौ भवदाश्रयौ तौ हरिस्मृतिर्नोस्त्विति नेमतुस्तान् तदेतदाज्ञाय भवानवाप्तः सहैव लक्ष्म्या बहिरम्बुजाक्ष खगेश्वरासार्पितचारुबाहुः आनन्दयंस्तात् अविराममूर्त्या स्तुवतो मुनीन्द्रान् अनन्यनाथावत पार्षदौ त्वौ संरम्भयोगेन भवैस्त्रिभिर्माम् उपेतमित्यात्थ कृपण्यगादि त्वदीयभृत्यावत कश्यपात्तौ सुरारिवीरा उदितौ दितौ द्वौ सन्ध्या समुत्पादन कष्टचेष्टौ यमौ च लोकस्य यमाविनान्यो हिरण्यपूर्वः कशिपुकिलेकः परा हिरण्याक्ष इति प्रतीतः उभौ भवन्नाथमशेषलोकं उषान्यरुन्दां निजवासनान्दौ तयो हिरण्याक्ष महासुरेन्द्रः प्रणाय धावन्ननवाप्तवैरी भवत्प्रियां क्ष्मां सलिले निमज्य चचार गर्भार्जुनतन् तदावान् ततो जलेशात् सदृशं भवन्तं निशम्य बभ्राम गवेशयंस्त्वां भक्तैकदृश्यस्य कृपानिधे त्वं निरुन्धिरोगान् मरुदालयेश इति श्रीमन्नारायणीये सनकादीनां वैकुण्ठप्रवेशवर्णनं जयविजयशापवर्णनं हिरण्याक्ष हिरण्यकशिपोत्पत्तिवर्णनं नाम एकादशं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ द्वादशं दशकं वराहावतारवर्णनं भूम्युद्धरणवर्णनं च स्वायंभुवो मनुरथो जनसर्गशीलः दृष्ट्वा महीमसमये सलिले निमग्नाम् स्रष्टारमाप शरणं भवदङ्घ्रिसेवा तुष्टाशयं मुनिजनैः सह सत्यलोके कष्टं प्रजा सृजति वनि निर्मग्नस्थानं सरोज भव कल्पय तत्प्रजानाम् इत्येव इत्येवमेव कथितो मनुना स्वयंभूः अम्बोरुहाक्ष तव पादयुगौ व्यचिन्तीत् हा हा विभो जलमहन्य बिम्ब पुरस्तात् अद्यापि मज्जति मही किमहं करोमि इत्थं त्वदङ्घ्रियुगलं शरणय्यथोऽस्य नासापुटात् समभव शिशुकोलरूपी अंगुष्टमात्रा वपुरुत्पतितः पुरस्तात्
भूयोत्थ पुंभित् सदृशः सजृम्भयथास्त्वम् अभ्रे तथाविधमुदीक्ष्य भवन्तमुच्चैः विस्मेरतां विधिरगात् सहसूनुभिः स्वैः ओसा ओसावचिन्त्य महिमा कुटिरुत्थितो मे नासापुटात् किमु भवेद् जितस्य माया इत्थौ विचिन्त्य तै दातारि शैलमात्रा तद्यो भवन किल जगजर्चित घोरघोरम् तन्ते निनादमुपकर्ण्य जनस्तपस्ताः सत्यस्थिताश्च मुनयो नुनुवुर्भुवन्तम् तत्स्तोत्र हर्षुलमनाः परिणत्य भूयः तोया तोयाशयौ वातरस्त्वम् ऊर्ध्वप्रसारी परिधूम्रविधूतरोम प्रोक्षेपित बालधिरावाङ्मुखघोरघोणः तूर्णप्रदीर्ण जलदः परिघूर्ण दक्षिणा स्तोतृन्मुनीन् शिशिरयन्नवतेरि तत्त्वम् अंतर्जलं तदनु संकुल नक्रचक्रं भ्राम्यत्तिमिङ्गिलकुलं कलुषोर्मिमालम् आविश्य भीषण रवेण रसातलस्तान् आकम्पयन् वसुमती मगवेशयन् स्वाम् दृष्ट्वा तदैत्य हतकेन रसातलान्ते संवेशितां झटिति कूटकिटीर्विभूत्वम् आपातु कान विगणय्य सुरारिकेष्टान् दंष्टान् पुरेण वसुधामददा सलीलम् अभ्युद्धरन्नतधरान् दशनाग्र लग्न मुस्ताङ्कुराङ्कित इवाधि कपीवरात्मा उद्रगोत सलिला जलधेरुदञ्चन् क्रीडा वराह वपुरीश्वर पाहि रोगात् इति श्रीमन्नारायणीये वराह अवतार वर्णनं भूमिद्धरण वर्णनं चेति 12 दशकं समाप्तं। नारायणाखिल गुरो भगवन् नमस्ते। नारायणाखिल गुरो भगवन् नमस्ते। अथ 13 दशकं हिरण्याक्षवदवर्णनं। हिरण्याक्षं तावत् वरद भवदन्वेषण परं चरन्तं सावर्ते पयसि निज जङ्गा परिमिते भवद्भक्तो गत्वा पटुतीर्नारदमुनिः शनैरुचे नन्दन् धनुजमपि निन्दंस्तव बलं समायावि विष्णुर्हरति भवदीया वसुमती प्रभो कष्टं किमिदमिति तेनाभिगतितः नदन्क्वासोपासा विदित मुनिना दर्शितपतः भवन्तं सम्प्रापात् धरणिधर मुदकात् अहो आरण्योऽयं मृग इति हसन्तं बहुतरैः दुरुक्तैर्विद्यन्तं दितिसुतमवज्ञाय भगवन् महीन् दृष्ट्वा दंष्ट्रा शिरसि चकितां स्वेन महसा पयोधावादाय प्रसभमुदयुक्ता मृदविधौ गदा पापो दैत्यै त्वमपि हि गृहीतोन्नतगदः नियुद्धेन क्रीडन् घटकटरवोत्पुष्टवियता प्रणालोकौत्सुक्यान् मिलति सुरसङ्गे द्रुतममुं निरुन्ध्या सान्ध्यातः
प्रथममिति धात्रा जगदिशे गदोन्मर्दे तस्मिन् तव खलु गदायान्दिति भुवः गदाघातात् भूमौ झटितिपतिता यामहः भोः मृदुस्मेरायस्त्वं तनुजकुले निर्मूलनचनम् महाचक्रं स्मृत्वा करभुवि ददानो रुचिषे ततः शूलकाला प्रतिवसरति दैत्यविसृजति त्वयि चिन्तन्तेन करकलितचक्रप्रहरणात् समारुष्टौ मुष्ट्या स खलु विदुस्तं स्वां समवेत् विदुस्तं स्वां समतनोत् गलन् माये माया त्वयि किल जगन् मोहनकरीः भवच्चक्रज्योतिष्कणलपनिपातेन विद्युते ततो माया चक्रे विततद्घन रोषान्धमनसं गरिष्ठाभिर्मुष्टिर्प्रहृतिभिरभिनग्नन्तमसुरम् स्वपादाङ्गुष्ठेन श्रवणपदमूले निरवधिः महाकायासोऽयौ तव चरणपात प्रमथितः गलद्रक्ता वक्त्रात् दपतदृशिभिः श्लाघितहृतिः तदा त्वामुद्धाम प्रवदपर विद्योतिहृदयाः मुनीन्द्रास्या सान्द्राभिस्तुतिभिरनुवन्नत वन्नज्वर वन्न मुनीन्द्रा सान्द्राभिस्तुतिभिरन्नुवन्नत्वरतनुम् त्वचिच्छन्दो रोमस्वपि उषगणाश्च चक्षुषि घृतं चतुर्होतारोङ्ग्रा सृगपि वदने चोदर इरा ग्रहा च जिह्वाया ते परपुरुषकर्णे च क्षमः विभो सोमो वीर्यन् वरदगलदेशोऽप्युपसदः मुनीन्द्रैरित्यादिस्तवन मुखरैर्मोदितमनाः महीयस्या मूर्त्या विमलतरकीर्त्या च विलसन् स्वदिष्ण्यं सम्प्रातः सुखरसविहारी मधुरिपोः निरुन्ध्यारोगं मे सकलमपातालयपते इति श्रीमन्नारायणीये हिरण्याक्षवधवर्णनं नाम त्रयोदशं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ चतुर्दशं दशकं कपिलो अवतारवर्णनम् समनुस्मृत तावताङ्घ्रियुग्मः समनुः पङ्कजं सम्भवाङ्गजन्म निजमन्तरमन्तराय हीनं चरितन्ते कथयन् सुखन्निनाय समये खलु तत्र कर्दमाख्याः गृहिणच्छाया भवदस्तदीयवाच ततसर्गरसो निसर्गरम्यं भगवं स्वामयुतं समासिषेवे गरुडोपरि कालमेघचक्रं विलसत्केलिसरोजपाणिपद्मम् हसितोल्लसिताननौ विभो त्वं वपुराविष्पुरुषे स्म कर्दमाय स्तुवते पुलकावृताय तस्मै मनुपुत्रीन्दयितान्न वापि पुत्रीः कपिलं च
सुतं स्वमेव पश्चात् स्वगतिं चाप्य स्वगतिं चाप्यनुगृह्य निर्गतो भूः स मनुष्यतरूपया महिष्या गुणवत्या सुतया च देवहूत्या भवदीरित नारदोपदिष्टः समगात कर्दममागति प्रतीक्षम् मनुनोपहृतं च देवहूतिं तरुणीरत्नमवाप्य कर्दमोऽसौ भवदर्चन निर्वृतोऽपि तस्यां दृढशुश्रूषणया ददौ प्रसादम् स पुनस्त्वदुपासन प्रभावात् दयिता कामकृते कृते विमाने वनिताकुलसङ्कुलो नवात्मा व्यहरद्देव पतेषु देवहूत्यै शतवर्षमत व्यथीय सोऽयं नवकन्या समवाप्य धन्यरूपाः वनयानसमुद्यतोऽपि कान्ताहितकृत तज्जनोत्सुकोऽनवात्सीत् निज भर्तृगिरा भवन्निषेव निरतायामथ देवहूत्यां कपिलस्त्वमजायथा जनानां प्रतयिष्यन् परमात्मन् तत्त्वविधां वनमेयुषी कर्दमे प्रसन्ने मत्सर्वस्वमुपादिशन् जनन्यै कपिलात्मक वायुमन्दिश्च त्वरितन्त्व परिपाहि मां गदोगात् इति श्रीमन्नारायणीये कपिलावतार वर्णनं नाम चतुर्दशं दशकं समाप्तम् नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते अथ पंचमं दशकं कपिलोपदेशवर्णनम् मतिरिह गुणसक्ता बन्धकृतेष्वसक्ता त्वमृते कृदपरुन्दे भक्तियोगस्तु शक्तिम् महदनुगमलभ्या भक्तिरेव वात्र साध्या कपिलतनुरिति त्वं देवहूत्यैन्यगादीः प्रकृतिमहदहङ्काराश्च मात्राश्च भूतान्यपि हृदपि दशाक्षी पूरुषः पञ्चविंशः इति विदितविभागो मुच्यते सौ प्रकृत्याः कपिलतनुरिति त्वं देवहूत्यैन्यगादीः प्रकृतिगतगुणौघैर्नाज्यते पुरुषोऽयं यदि तु सजति तस्यां तद्गुणास्तं भजेरन् मदनुभजन तत्त्वालोचनैः साप्यपेयात् कपिलतनुरिति त्वं देवहूत्यैन्यगादीः विमलमतिरुपातैर् विमलमतिरुपातैरासनाद्यैर्मदङ्गं गरुडसमधिरूढौ दिव्यभूषायुधाङ्गम् रुचितुलिततमालं शीतले शीलयेता शीलयेतानुवेलं कपिलतनुरिति त्वं देवहूत्यैन्यगादीः मम गुणगणलीला कर्णने कीर्तनाद्यैः मयि सरिदोगप्रत्यचितानुवृत्तिः भवति परमभक्तिः साहि मृत्योर्विजेत्री कपिलतनुरिति त्वं देवहूत्यैन्यगादीः अहह बहुलहिंसा संस्थितार्थैः कुटुम्बं प्रतिदिनमनुपुष्णन् स्त्रीजितो बाललाली विशतिः गृहसक्तो यातनां मध्य भक्तः कपिलतनुरिति त्वं देवहूत्यैन्यगादीः युवति जठरखिन्नो जात
जातबोधोऽप्यकाण्डे प्रसवगलितबोधपीडयोल्लङ्घ्य बाल्यम् पुनरपि बत मुह्यत्येव तारुण्यकाले कपिलतनुरितित्वं देवहूतेन गादीः पितृसुरगणयाजि धार्मिको यो गृहस्थः स च निपतति काले दक्षिणार्ध्वोपगामी मयि निहितमकामं कर्म तत्पदार्थं कपिलतनुत्वं देवहूत्यैन्यगादिः इति सुविदितवेद्यान् देवदेहे देवहूतिं कृतनुतिमनुगृह्य त्वं गतो योगिसङ्गैः विमलमतिरथासो भक्तियोगेन मुक्ता त्वमपि जनहितार्थौ वर्तसे प्रागुदीच्याम् परम किमु भोक्त्या त्वत्पदाम्बोजभक्तिं सकलभयविनेत्री सकमो सर्वकामोपनेत्रीं वदसि खलु दृढत्वं तद्विदु तद्विदूय मयान्मे गुरुपवनपुरेश त्वय्युपादत्स्व भक्तिम् इति श्रीमन्नारायणीये कपिलोपदेशं वर्णनं नाम पञ्चमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते इति श्रीमन्नारायणीये प्रथम स्कंदम प्रथम स्कंदम से पंचम पंचादश दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते